चंद्रमा मनसो जातश्चक्षुः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत। अयं पाठः वर्तते विवाह संस्कारे आश्वलायनगृहसूत्रस्य किं मतम् अस्ति। आश्वलायने किं चिन्तितं, यतो हि वेदस्य शाखाभेदेन गृहसूत्राणां प्रवर्तनं वर्तते। सर्वाणि गृहसूत्राणि सम्प्रति नोपलभ्यन्ते, तथापि आश्वलायनस्य यत् मतं वर्तते गृहसूत्रे तच्चिन्त्यते इदानीं। विवाह संस्कारः श्रौतस्मार्तकर्म संपादनाय प्रामुख्येन विधीयते। आधुनिकानां चिन्तनं भवति यद् विवाह संस्कारः संसारसुखाय वर्तते। तथा नास्ति। ग्रंथकारस्य चिन्तनं श्रौतस्मार्तकर्म संपादनाय, स्वर्गकामाय, स्वर्गफलाय, वंशविस्ताराय, पितृऋणमुक्तये, ऋणत्रयापाकरणाय विवाह संस्कारः कथितः। श्रोते अविवाहितस्य प्रवेशः क्वापि नैव अंगीकृतः। अज्ञाधानादेव श्रौतस्यारम्भः मन्यते। तत्रापि कृतविवाहस्य साक्षात् अवसरः। स्मार्ते कर्मणि ब्रह्मचारिणां क्वचित् प्रवेशः कल्पितः, यथा होमकर्मणि। नित्यहोमे अधीतवेदस्य ब्रह्मचारिणः स्वाध्यायशीलस्य कार्यमस्ति। अग्रे अन्यानि गृहयोक्तानि कर्माणि गृहशास्त्रावगतानि श्रूयन्ते। तेषु कर्मसु अधिकारः नैव सम्पद्यते, यतो हि तो दारकाले, विवाहकाले आवश्यकथ्याधानं दारकाले। इदानीं कर्ममीमांसायां सर्वथा अधिकारः प्राप्त्यर्थं, चतुर्वेद पुरुषार्थ सिद्ध्यर्थं, ग्रामे वसतिः करणार्थं च विवाहः विचार्यते। यस्य विचारः अस्ति यत् मम निवासः ग्रामे भवेत्, अध्ययनानन्तरं तस्य विवाहः संस्कारः प्रसंगेन सम्प्राप्तः भवति। विवाहः उद्वाहश्च पर्यायभूतौ स्तः। विवाहविधिना स्वीकृता कन्या मानव धर्मस्य पालनाय भवति, तथा च मानवर्धनाय, लोकरंजनाय, स्वर्गात् हेतवे च ज्ञायते। तत्रैव स्वेच्छया स्वीकृता कन्या लोके परलोके च निंदायाः कारणभूता मन्यते। तर्हि किं कर्तव्यं? जिने लोकापवादः न भवेत्, समाजे वातावरणे तस्य चर्चा न जायेत। कुत्र विवाहः कृतः, कस्मिन् वर्णे कृतः, केन विधिना सम्पादितः इति भवति महान् प्रश्नः। अस्य प्रश्नस्य समाधानम् एकैव वर्तते। वर्णाश्रमानुरोधेन गृहशास्त्रविधानपूर्वकं मर्यादया पाणिग्रहणं कार्य
कर्म संपादनीयम। आश्वलायनः बाह्वृचानां गृह्यस्य कृत्यम् उपदिदेश। बाह्वृच इत्युक्ते किं? ऋग्वेदः। सर्वप्रथमं प्रकरणेऽस्मिन् सूत्रकारेण कालो मीमांसितः। कालः कस्यापि अवसरः भवति, कालः भवति। यस्मिन् काले कृतं कर्म फलति, प्रसरति, युग युगान्तरं यावत् प्रतिष्ठितं भवति। कालः विवाहस्य कृते भवति न वा इत्यत्र सन्देहः विद्यते। ग्रन्थकारस्य आदर्शमार्गः सदा श्रौतमार्गे विद्यते। श्रौते प्राथमिकं कृत्यम् अग्न्याधानम्। अग्न्याधानस्य कृते ब्राह्मणग्रन्थेषु श्रोत्रसूत्रेषु च कालमहिमा विशेषेण स्वीकृतः। सामान्येन एकः पक्षः सम्प्राप्तः अमावास्यायाम् अग्न्याधानम्। अग्न्याधानम् अमावास्यायाम्। अत्रापि अनेके पक्षाः मासः नक्षत्रभेदाभ्यां मासनक्षत्रभेदाभ्यां मीमांसिताः। अतः ग्रन्थकारः भगवान् आश्वलायनः कालस्य माहात्म्यं महत्त्वं च अङ्गीकुर्वन् स्वमतं दार्ढ्येन प्रास्तौत्। तत्र प्रथमं सूत्रं वर्तते उदगयन आपूर्यमान पक्षे कल्याणे नक्षत्रे चौलकर्मोपनयन गोदान विवाहाः। उदगयन आपूर्यमान पक्षे आश्वलायनस्य मतं वर्तते। तत्रैव पारस्करः वाजस्नेयी शाखायाः गृह्यसूत्रं वर्तते पारस्करगृह्यसूत्रम्। तत्र कः कालः प्रदर्शितः? उद्गयन इत्युक्ते उत्तरस्यां दिशि यदा भगवान् सूर्यः उद्गच्छति। उत्तरायणे आपूर्यमान पक्षे शुक्लपक्षे कल्याणे नक्षत्रे ज्योतिषशास्त्र सम्मते अनुमोदिते शुभे नक्षत्रे विवाहः प्रशस्तः। कालस्य निर्णयः ज्योतिषशास्त्रेण विधीयते। तस्मात् गणकानां मतं सादरं ग्राह्यम्। गणकः ज्योतिषकः, ज्योतिषशास्त्रमर्मज्ञः। गणको भवति पंचांगवित्। पंचांगम जानाति, तिथि वारं च नक्षत्रं योगः करणमेव च ते पंचांगमितीर्यते। अस्य पक्षस्य प्रायेण सर्वेषु गृह्यसूत्रेषु समादरः पठ्यते, दृश्यते, अवलोक्यते च। अस्मिन् पक्षे विवाहस्य कृते प्राथम्येन षण्मासात्मकः कालः एव प्रसिद्ध्यति। यतो हि उत्तरायणं षण्मासावधि जायते। अर्थात मकर संक्रांति मिथुन संक्रांति यावत् विवाहस्य अवसरः संभवति। अत्रापि आपूर्यमान पक्षे कल्याणे नक्षत्रे च विवाहः पठितः समादृतः। सम्यक् परीक्षणेन एकस्मिन् संवत्सरे स्वल्पः एव मुहूर्तः प्राप्यते। तस्मात् शास्त्रकारः वैकल्पिकं पक्षं विचारयामास। सार्वकालम् एके विवाहम्। ग्रन्थकारः पश्यति यत् तस्य पर्यायाः तस्य अन्वयाः आगामिन्यः याः प्रजाः भविष्यन्ति ताः सर्वाः कर्म षण्मासावधौ
स्थास्यन्ति तस्मात् सर्वकालम एके एके आचार्याः संप्रदायवादिनः स्वीकुर्वन्ति यत् सर्वकालिकं यदा इच्छेत् विवाहः प्रशस्तः। आश्वलायनस्यैव सूत्रम्। विवाहस्य कृते नात्र अध्ययन विचारः न च नक्षत्र विचारः प्रसरति तर्हि किं विधेयम्। यस्मिन् कस्मिन् मासे विवाहः विधेयः तस्मात् केचन वदन्ति सर्वे मासाः विवाहस्य परन्तु अयमपि पक्षः सामाजिकैः न गृह्यते सामाजिकैः नाङ्गीक्रियते सर्वे मासा विवाहस्य तथा न भवति। अत्रापि मुहूर्तशास्त्रविशेषज्ञः किञ्चित् विशिष्टं ब्रूते तस्मात् देशे विवाहस्य उपक्रमे भिन्ने काले दृश्यते। देशे देशे भारतस्य मध्ये तो विवाहस्य कालः समग्रे भारते एकः कालः नैव धारितः नैव अङ्गीकृतः नैव स्वीकृतः सामाजिकैः। अत्रेदं ज्ञातव्यं भवति यत् भारते विवाहस्य कालः ज्योतिर्विज्ञैः अवश्यमेव विचार्यते। स्वातन्त्र्येण मुहूर्तस्य विचारः क्वापि नैव प्रवर्तते। प्रायेण विश्वस्मिन् सम्पूर्णे भूभागे कालचिन्तनम् अवश्यमेव कुर्वन्ति सामाजिकाः। सर्वत्र कालचिन्तनं विना न क्वापि विवाहः सम्पद्यते। सर्वकाले विवाहे सर्वकालम एके एके प्रबलः पक्षः श्रूयते। यदि अयनस्य विचारो भवति तन्मध्ये कन्या यदि ऋतुमती स्यात् तर्हि पितृवंशे दोषः श्रूयते। अतः दोष निवारणाय यस्मिन् कस्मिन्नपि काले विवाहः विधेयः इति कश्चित् तो पक्षः भवति परन्तु नायं पक्षः। अस्मिन् मते प्रमुखः यतो हि एकादशे द्वादशे वर्षे कन्या रजस्वला जायते। 8 वर्षा भवेत् गौरी 9 वर्षात् रोहिणी 10 वर्षात् भवेत् दुर्गा अत ऊर्ध्वं तु रजस्वला। तर्हि किं कर्तव्यं? 10मे वर्षे कन्यायाः विवाहः नैव कर्तुं शक्यते। यतो हि पुराणादौ यासां कन्यानां विवाहः प्रसङ्गः श्रूयते ताः सर्वाः प्राप्तयौवनाः विद्यन्ते। न तत्र पुराणादौ तो अल्पे वयसि विवाहस्य क्वचित् प्रसङ्गः समायात्। यत् पुराणादौ ताः प्राप्तयौवनाः उपचयोपि श्रूयते। अपरत्र स्वयंवरस्य यः उपक्रमः शास्त्रकारेण निरूपितः तत्र सर्वत्र कन्यानां मनोबुद्धिगात्राणां च परिपाकः एव उपलभ्यते। कस्याः कन्यायाः स्वयंवरः स्यात् कथं वरिष्यति यावत् असौ न जानाति यावत् विवाहस्य कः लाभः कः पक्षः दृढतरः अनेन कृतेन कर्मणा किं जायते। अतः क्वचित् को बाल विवाहः क्वचित् कः बाल विवाहः प्रसंगः। अतएव इदानीं समग्रे भारते वर्षे प्रबुद्धानां समाजे ऋतुमतीनां कन्याकानाम् एव विवाहः भवति।
न तो 8 वर्षा 9 वर्षा 10 वर्षा यत पुराणादौ तो प्राचीन पद्धतौ श्रूयते तथा विधा कन्या न विवाह्यते तासां कन्यानां विवाहः इदानीं भारते शून्यं भवति। क्रियते चेत् विवाहस्य खण्डनं जायते। सर्वकारस्य सिद्धान्ते तादृशः विवाहः नैव स्वीकरणीयः। अयं च संवैधानिकः स्वस्थो मार्गः। अतः बालविवाहस्य दार्ढ्येन तर्केण शास्त्रीयपक्षेण स्वास्थ्यविज्ञानाश्रयेण च विरोधः कर्तव्यः विधेयश्च। विवाहविधौ प्रथमं वरस्य परीक्षणम् अथवा वरकुलस्य परीक्षणम्। कस्य परीक्षणं? सामान्यं श्रूयते आदौ तात वरं पश्येत् पश्चात् कुलशीलयोः। आदौ तात वरं पश्येत्। विवाह योग्यः यः वरः वर्तते तं पश्येत्। वैवाहिकं वरं परीक्षेत्। द्वितीयः पक्षः कुल परीक्षणं, वंशस्य परीक्षणं, वरस्य स्वास्थ्य परीक्षणं, सौंदर्य परीक्षणं वा रूपविज्ञानस्य महत्त्वम् अलङ्कारिकैः निरूपितं। रूपविज्ञानस्यापि महत्त्वं भवति। कुरूपः वर्तते वरः, अक्षणाकानः वर्तते, कर्णेन बधिरः वर्तते, पादेन खञ्जा अस्ति, हस्ताभ्यां विहीनः वर्तते, तथा च उन्मत्तः वर्तते। तादृशस्य धनाढ्यस्यापि ग्रहणं न कर्तव्यम्। रूपं दृष्ट्वा जनः मुग्धो भवति। सामाजिकः प्राथम्येन रूपं दृष्ट्वा आहा अहो किं विचित्रं किं वैशिष्ट्यम् अस्य वरस्य सौन्दर्यं दृश्यते अलौकिकं तत्त्वं तेजोमयं वपुः वर्तते अस्य। विशेष्य चञ्चलो जनः स्वरूपं दृष्ट्वा मुग्धो जायते। इयं मुग्धता सर्वथा त्याज्या। केवलं बाह्यकलेवरं दृष्ट्वा यतो हि शास्त्रम् अस्माकं मार्गदर्शनाय विद्यते। शास्त्रस्य उपदेशः धैर्येण भाव्यं वरं पश्येत् इत्यत्र वरस्य सर्वतः परीक्षणम् उपन्यस्तं। सर्वतः परीक्षणम् इत्युक्ते किं? वर परीक्षणं ग्रन्थः वर्तते। क्वचित् वर परीक्षणस्य विधिः। परीक्षणं परि सर्वतो भावेन अवलोकनं निरीक्षणं सूक्ष्मेक्षया केवलेन रूपविज्ञानेन जीवनं न प्रचलति। गार्हस्थ्य जीवने रूप प्रदर्शनस्य महत्त्वं नैव भवति। नो चेत् इदानीं किं वर्तते इंटरनेट माध्यमेन यथा युवानः युवत्यश्च रूपं धनं च दृष्ट्वा मुग्धाः जायन्ते न तत्र वरस्य कन्यायाः परीक्षणं भवति। तस्मात् प्रातः विवाहः सायं च विच्छेदः। धैर्यपूर्वकं सर्वं कृत्यं सम्पादनीयं। तस्मात् आश्वलायनः सूत्रयामास कुलमग्रे परीक्षेत ये मातृतः पितृतश्चेति यथोक्तं पुरस्तात्। वर परीक्षणं सूत्रोक्तं विधानेन कर्तव्यं। कुल परीक्षणं सर्वप्रथमं। वरस्य मातृकुलं पितृकुलं च धर्मशास्त्रेषु महापातकोपपातकानां विस्तृतेन विमर्शः प्राप्यते। महापातकादि दोषरहितः सर्वथा वंशः
तो प्रशंसनीयः। केचन दोषाः सर्वत्र श्रुताः, कृतघ्नश्च गोघ्नश्च ब्रह्मः गुरुतल्पकः स्त्रीबालघातकश्चैव सुरापः विशलीपतिः। एतेषां दोषाणां वरस्य मातृपक्षे पितृपक्षे च स्पर्शः न स्यात्। अपस्मारादिदोषश्च उभयत्र वंशे न भवेत्। कश्चिद् वंशानुगतः रोगः व्याधिः अल्पायुः अपस्मारः कदाचित् मृगीरोगः मृगी भवति मूर्छा प्राप्यते वरः पुरुषः यत्र यस्मिन् वंशे पुण्यकर्मणां धर्माणां च अतिशयेन संग्रहः विद्यते तत्रैव कन्यायाः विवाहः प्रशस्तः। तस्मात् आश्वलायन स्रोतसूत्रे ये मातृतः पितृतश्च दश पुरुषं समनुष्ठिता विद्या तपोभ्यां पुण्यैश्च कर्मभिर्येषाम् उपलभ्यतो न ब्राह्मण्यं निनयेयुः पितृतश्चैके। सूत्रं लंबायमानं दीर्घाकारं वर्तते। यद्यपि मातृवंशस्य पितृत्वं पितृवंशस्य च प्रामुख्येन ग्रहणं विद्यते तथापि एकेषाम् आचार्याणां मते पितृवंशस्यैव प्रामुख्यं भवति। मातृवंशस्य तत्र त्यागः विधेयः यतो हि बीजप्रदः पिता मन्यते। अत्र प्रसंगेऽस्मिन् विचारणीयः भवति यो हि वरः दृश्यते स कुतः आगतः। अस्य वरस्य प्रकृतिः कीदृशी। आकाशात् न कोऽपि आगच्छति न पतति। निश्चितम् अस्य किमपि कारणं संसारे विद्यते। कारणं विना कार्यसिद्धिः दुर्लभा। कार्यं दृष्ट्वा सर्वं ज्ञानं नैव भवितुमर्हति। अतः पितृगुणस्य परीक्षणं शास्त्रविधिना कर्तव्यमेव। अत्र कुलपरीक्षणात् किं फलितं? कथं कुलपरीक्षणं किं फलितं? कथं कुलपरीक्षणं कर्तव्यं? कन्यां प्रयच्छेत् कुलपरीक्षणं कृत्वा तन्न वरपरीक्षणमन्तरम् आयाति कस्मै वराय कन्या देया इति जिज्ञासायाम् आह बुद्धिमते कन्यां प्रयच्छेत्। आश्वलायनः ब्रूते बुद्धिमते कन्यां प्रयच्छेत्। बुद्धिमते धनवते नहीं, बुद्धिमते बलवते नहीं, बुद्धिमते। अयं बुद्ध्याः मनुष्यः अर्थम अनर्थम च जानाति। अर्थस्य सम्पादनम् अनर्थस्य च त्यागः कर्तव्यः सर्वथा सर्वदा च। अतः तथैव कन्यायाश्च गुणाः सन्ति। बुद्धिरूपशीललक्षण संपन्नाम् अरोगम उपयच्छेत्। अरोगाम उपयच्छेत्। बुद्धिरूपशीललक्षण संपन्नाम् अरोगाम उपयच्छेत्। अत्रापि आदौ बुद्धिः रूप शील लक्षण संपन्नाम अरोगाम उपयच्छेत्। कन्यायाः ये गुणाः पठिताः प्रायेण एते गुणाः वरस्यापि कृते वर्तन्ते। यत्र गुणाः कथिताः तेषां गुणानां परीक्षणं साधारणं नास्ति। अद्यापि कन्या परिदर्शनाय
कन्या परीक्षणाय बहवः जनाः गच्छन्ति। किं तत्र परीक्षणं क्रियते, किं विधीयते? परीक्षणे त्रुटि अवश्यमेव जायते। तस्मात् आश्वलायनो वदति दुर्विज्ञेयानि लक्षणानीति। दुर्विज्ञेयानि लक्षणानीति। दुःखेन विज्ञेयानि ज्ञातव्यानि लक्षणानि भवन्ति। तर्हि किं कर्तव्यं? लक्षणं विनैव संस्कारं कुर्यात् नैव इति वक्तुं शक्यते। अस्माकं परीक्षणपद्धतौ सन्ति बहूनि लक्षणानि, तस्मात् अन्यत् किञ्चित् परीक्षेत्। परीक्षणं विना कदाचित् विवाहः नैव करणीयः, नैव विवाहं न कुर्यात्। किमस्ति अन्यत् परीक्षणम् इत्यत्र आह। कन्यायाः अन्यत् परीक्षणं किं वर्तते अग्रे कथयिष्यामि।